इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। जम्मू कश्मीरे अमरनाथ मन्दिरस्य पार्श्वे मेघ विस्फोटानन्तरं रक्षोद्धार कार्यं प्रचाल्यमानं वर्तते। तीर्थयात्रिषु 15 जनाः मृत्युम् उपगताः, 65 जनाः व्रणिताः सन्ति। राष्ट्रपतिः रामनाथ कोविन्दः नवदिल्ल्याम् आयोजितं युवा सम्मेलनं सम्बोधयन् प्रोक्तवान् यत् भारतस्य युवानः विश्वे ख्यातिम् अर्जयन्ति। केन्द्रीयः गृहमन्त्री अमितशाहः राजस्थानस्य जयपुरे नॉर्दर्न जोनल काउंसिल इति उत्तर क्षेत्रीय परिषदः 30वें उपवेशनस्य अध्यक्षतां कृतवान्। प्रधानमंत्री नरेन्द्र मोदी झारखण्डस्य देवघरे अस्य मासस्य 12वीं तिथौ नैकासां परियोजनानां आधारशिलां स्थापयिष्यति। नैकाः परियोजनाः चापि उद्घाटयिष्यति। अपि च जापान प्रधानमन्त्रिणः शिंजो आबे वर्यस्य निधनम् आलक्ष्य देशे अद्य शोकः अनुपालितं गतः। तत्रैव क्वाड देशाः अपि संयुक्त वक्तव्यं प्रकाश्य तदीय निधनम् अनुशोचितवन्तः। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। जम्मू कश्मीरे अमरनाथ मन्दिरस्य पार्श्वे मेघ विस्फोटानन्तरं रक्षोद्धार कार्यं प्रचाल्यमानं वर्तते। जम्मू कश्मीर आरक्षिबलं, राष्ट्रिय आपदा मोचन बलं, अन्ये च आरक्षिबलानि रक्षोद्धार कार्येषु संलग्नानि सन्ति। तीर्थयात्रिषु 15 जनाः मृत्युमुपगताः। अधुना यावत् अस्याम् घटनायाम् 65 जनाः व्रणिताः सन्ति। घटनायाः अनन्तरं पहलगामः बालतल च उभाभ्याम् स्थलाभ्याम् यात्रा अस्थायित्वेन स्थगिता कृतास्ति। एताम् घटनाम् पश्यन् कश्मीरे स्वास्थ्य सेवाः निदेशालयाः स्वकर्मचारिणाम् अवकाशम् निरस्तीकृतवन्तः। राष्ट्रपतिना रामनाथ कोविन्देन प्रोक्तं यत् 30-उत्तर-2000तमं वर्षं यावत् भारतं विश्वस्य बहुषु युवजनसंख्यायुतुषु देशेषु अग्रणी भविष्यति। संयुक्त राष्ट्र जनसंख्या कोषस्य विवरणानुसारं श्रीकोविन्देन उक्तं यत् देशस्य प्रगत्यै विकासाय च यूनाम् अधिकतमं योगदानं दातव्यम्। नवदिल्ल्याम् आयोजितं युवा सम्मेलनं सम्बोधयन् श्रीरामनाथ कोविन्देन प्रसन्नता प्रकटिता। प्रोक्तं यत् भारतस्य युवानः विश्वे ख्यातिम् अर्जयन्ति। श्रीकोविन्देन भणितं यत् भारतीय युवानः न केवलं औषधि प्रौद्योगिकी सूचना तकनीकी क्षेत्रे अपि तु विविधेषु क्षेत्रेषु उपलब्धिं प्राप्नुवन्ति। स्वामी विवेकानन्दं स्मरता राष्ट्रपतिना प्रोक्तं यत् तस्य युवशक्तिषु अटूट विश्वासः आसीत्। केन्द्रीयः गृहमन्त्री अमितशाहः राजस्थानस्य जयपुरे नॉर्दर्न जोनल काउंसिल इति उत्तर क्षेत्रीय परिषदः 30वें उपवेशनस्य अध्यक्षतां कृतवान्। राजस्थानस्य मुख्यमंत्री अशोक गहलोतः, हरियाणायाः मुख्यमंत्री मनोहरलालः, हिमाचल प्रदेशस्य मुख्यमंत्री जयराम ठाकुरः, दिल्ली लद्दाखयोः च उपराज्यपालौ विनय कुमार सक्सेना, आरके माथुरः अथ अनेके वरिष्ठाः अधिकारिणः अस्मिन् उपवेशने सहभागं कृतवन्तः।
उपवेशने आन्तरिक सुरक्षा मार्ग परिवहन उद्योग जल ऊर्जादिकं समेत्य अनेकानि प्रकरणानि चर्चितं गतानि। अवधेयं यत् उत्तरक्षेत्रीय परिषदि राजस्थान हरियाणा हिमाचल प्रदेश पंजाब जम्मू कश्मीर लद्दाख दिल्ली चंडीगढ़ राज्यानि समाविशन्ति। एतस्य उपवेशनस्य उद्देश्यम् उक्त राज्यानां मध्ये सहयोगं समस्यानां सम्मिलित समाधानं अथ राज्यानां उत्कर्षताम् अस्ति। संस्कृत वार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एयर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री नरेन्द्र मोदी झारखण्डस्य देवघरे अस्य मासस्य द्वादश्यां तिथौ नैकासां परियोजनानां आधारशिलां स्थापयिष्यति। सममेव सः तत्र नैकाः परियोजनाः चापि उद्घाटयिष्यति। परियोजनासु 16,000 कोटि रूप्यकाणां व्ययः निर्धारितः अस्ति। परियोजनानां निर्माणेन तत्र राज्ये आधारभूत संरचनाः सुदृढाः भविष्यन्ति। सम्पर्क सुविधायाः समेधनेन जनजीवनं सरलं भविष्यति। एतेन राज्ये सामाजिक आर्थिक समृद्धिः चापि दृढतरा भविष्यति। प्रधानमंत्री देवघरे विमानपत्तनस्थलस्य चापि उद्घाटनं करिष्यति। एतेन बाबा बैद्यनाथ धामनः कृते साक्षात् विमानसेवा उपलब्धा भविष्यति। अवधेयं यत् देशस्य श्रद्धालुभ्यः बाबा बैद्यनाथ धामस्थलम् इदं धार्मिकस्थलम् अस्ति। ततः परं सायंकाले प्रधानमंत्री पटनानगरे बिहार विधानसभायाः शताब्दी समारोहम् उपलक्ष्य आयोक्ष्यमाणस्य कार्यक्रमस्य समापनसत्रं सम्बोधयिष्यति। प्रधानमंत्री नरेन्द्र मोदी अमेरिकायाः राष्ट्रपतिः जो बाइडन ऑस्ट्रेलिया देशस्य प्रधानमंत्री एंथनी एल्विजश्च जापानस्य पूर्व प्रधानमंत्रिणः शिंजो आबे वर्यस्य निधनम् आलक्ष्य एकस्मिन् संयुक्त वक्तव्ये उक्तवन्तः यत् श्री आबे जापान देशस्य सम्बन्धेषु क्रान्तिकारी परिवर्तनार्थं सशक्त नेता आसीत्। विदेशमंत्री डॉक्टर एस जयशंकरः अद्य भारते स्थितस्य जापानस्य दूतावासम् उपेत्य जापान प्रधानमंत्रिणः निधनमालक्ष्य राजदूताय शोक संवेदनाः प्रकटितवान्। सः ट्वीट संदेशे कथितवान् यत् शिंजो आबे वर्यः भूयोपि दशकद्वयात् भारतेन सह सम्बन्ध समेधनाय कार्यं कुर्वन् आसीत्। अवधेयं यत् जापान प्रधानमन्त्रिणः शिंजो आबे वर्यस्य निधनम् आलक्ष्य देशे अद्य शोकः अनुपालितं गतः। तत्रैव क्वाड देशाः अपि संयुक्त वक्तव्यं प्रकाश्य तदीय निधनम् अनुशोचितवन्तः। जम्मू कश्मीरस्य दीरानगर क्षेत्रे भारत पाकिस्तान अन्ताराष्ट्रिय सीम्नि 19 वर्षानन्तरं विगतदिनात् दलहन इति दलितान्नस्य रोपणं प्रारब्धम्। अवसरेऽस्मिन् कठुआ क्षेत्रस्य उपायुक्तः राहुल पाण्डेयः आश्वासनं दत्तवान् यत् कृषि विभागः कृषकाणां सर्वसम्भवं सहयोगं करिष्यति। कृषि विभागः जम्मू क्षेत्रस्य निदेशकः केके शर्मा च कृषकेभ्यः अस्मिन् क्षेत्रे 19 वर्षानन्तरं रोपणाय शुभेच्छां प्रदत्तवन्तौ। केन्द्रीय मन्त्रिणा डॉ जितेन्द्र सिंहेन पंचायती राज संस्थाः तदीयाः प्रतिनिधयः च प्रधानमन्त्रिणः मोदिनः स्वास्थ्य हिताय प्रारब्धानां योजनानां अनिवार्य सन्देशवाहकत्वेन प्रतिपादितम्। सः उक्तवान् यत् निर्धारित स्थलानां 50 जनैः चिताः सन्ति। तेषां कार्यं जनकल्याणकारि योजनाभिः प्रत्येकमपि ग्रामवासी लाभान्वितः स्यात् इति सुनिश्चयनम् अस्ति। वार्ताः।